अहं तस्माद् सर्वभूतान् जम्मा पशुस्त्राजग्रे वायव्यानारण्या ग्राम्याच्च ये तस्मादन्या सर्वभूतानि च अहं सामानि निरे च ग्राम्याश्च ये तस्मादन्या सर्वभूतानि च सामानि जग्निरे छन्दागोऽसि जग्निरे तस्माच्चाता जजावजः तं जन्नं बरेह प्रोक्षण पुरु तम रतहं तेन देवा अजयन्त साध्यारिकय च ये तत्पुरुषं व्यददुः कतिदाव्यकल्पयन्नामुखं किमसासित् किमूरोपादा उच्यते ब्राह्मणो समगमासिदबाहो राजन्यः कृतः भूरोतरस्मेष्यः प्रव्याघ्रो शूद्रं रमामनसो जातचक्षोः सुरजो जजाजता क्षोत्राद्वायुष प्राणिसमुखादिनिरजाय नाभ्यायासीदन्तरिषगोऽसि षडोद्योः समप्रददा पृभ्यां भूमिदिशा श्रोत्रामचालोकाय कृपयन्ना कविकाथे वाचमचन्वता वचन्तो चाक्षी चाच्यङ्ग्रे च मैस्म सृच्छभिः सप्चाचाचन्परिश्रीः सप्तमितः कृताः चेवाचन्दनवाना अभ्रन् पशुं मातनेन नमयसन्दसेवासानि शर्मान् प्रथमान्या छन्ना चेहनाकम् ससन्ति पूर्वे छात्याः सन्ति चेवाः